ॐ नमः शिवाय। श्री चंद्रमौलीश्वर वर्णमाला स्तोत्रम्। श्रीशात्मभूमुख्यसुरार्चिताङ्घ्रिं श्रीकण्ठशर्वादिपदाभिधेयं श्रीशङ्कराचार्यहृदब्जवासं श्रीचन्द्रमौलीशमहं नमामि। चण्डांशु शीतांशु कृशानुनेत्रं चण्डीशमुख्यप्रमथेढ्यपादं षडास्य नागास्य सुशोभिपार्श्वं श्रीचन्द्रमौलीशमहं नमामि। द्रव्यादिसृष्टिस्थितिनाशहेतुं रव्यादितेजांस्यपि भासयन्तं पव्यायुधादिस्तुतवैभवं तं श्रीचन्द्रमौलीशमहं नमामि। मौलिस्फुरज्जह्नुसुतासितांशुं व्यालेशसंवेष्टितपाणिपादं शूलादिनानायुधशोभमानं श्रीचन्द्रमौलीशमहं नमामि। लीलाविनिर्धूतकृतां तदर्पं शैलात्मजासंश्रितवामभागं शूलाग्रनिर्भिन्नसुरारिसङ्घं श्रीचन्द्रमौलीशमहं नमामि। शतैः श्रुतीनां परिगीयमानं यतैर्मुनीन्द्रैः परिसेव्यमानं नतैः सुरेन्द्रैरभिपूज्यमानं श्रीचन्द्रमौलीशमहं नमामि। मत्तेभकृत्या परिशोभिताङ्गं चित्ते यतीनां सततं वसन्तं वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि। हंसोत्तमैश्चेतसि चिन्त्यमानं संसारपाथोनिधिकर्णधारं तं सामगानप्रियमष्टमूर्तिं श्रीचन्द्रमौलीशमहं नमामि। नतागहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपं हतान्दकं हृद्यपराक्रमं तं श्रीचन्द्रमौलीशमहं नमामि। मायातिगं वीतभयं विनिद्रं मोहान्तकं मृत्युहरं महेशं फालानलं नीलगलं कृपालुं श्रीचन्द्रमौलीशमहं नमामि। मित्रं हि यस्याखिलशेवधीशः पुत्रश्च विघ्नौकविभेददक्षः पात्रं कृपायाश्च समस्तलोकः श्रीचन्द्रमौलीशमहं नमामि। इति श्रीचन्द्रमौलीश्वरवर्णमालास्तोत्रम्। ॐ नमः शिवाय।